thanking him only for the big opportunity. The 7 days program, the highlight is every day one day. Tomorrow morning, I think Australia, evening Malaysia, evening Hong Kong, like that every day. If you do, please do join. Especially we request all the group, Mandali heads, everybody should be with all over, so that the entire world is one, entire world is controlled by Sriman Narayanan. Do that. And on the 25th day, being Vaikuntha Ekadasi, our last day, we have the conference, Power of Vishnu Sahasranamam. It's very important to see. I think about 250 people can join the link. Everybody should join it. The paper presentation from students of 10, 11, 12 students in India are going to present paper. In fact, there are about 20 students. We are filtering to 4 to give the science and Sahasranamam. Sahasranamam, how it is going to help us in wealth, health, and also prosperity and career development, like that. Very interesting subject, especially for school going children about 10th and 9th standard, like that. All of us should work also on YouTube, but many people can. I'm keen that all Mandali heads of the head should participate. Also, daily morning we have that Tirupavi morning 7:30 to 8 o'clock by Madhusudanan Swami in Triplicane, Chennai. But all of you know the importance of Tirupavi in the month of Margadi. They say even better than Sahasranamam, Vishnu Sahasranamam in this month alone, because Swamiji wants the under Tirupavi. That is why we focus more on this. And daily morning 3:30 to 4, our Vishwas team, now the global team is also joining the same link. I think the same link. You can also join. But if you must listen to that 7:30 to 8 o'clock Upanyasam by Madhusudanan Swami, because in the tomorrow only, today he gave only introduction. From tomorrow, in the 6 days, he will complete all the 30 pasuram, 30 shlokas, because it's more important in the month of Margadi, and also it is as important as Vishnu Sahasranam. That is why we have included in this agenda. And you all know that we have now standardized our starting of batches every month, the first week. We start and close by end of this month, like that. Nearly about last 2 months, we have been conducting about 20 classes, of which 6-7 abroad, and another 14 local. 14 local means it has got Telugu, 4-way batches, Tamil, Kannada, Hindi, Malayalam, like that. And abroad, we have a good response. Even now, I understand that more than 15 people are waiting for the classes to be started on 4th of January. The link is same. You can tell your friends, relatives all over the world to join this class, so that once they join the class, they automatically become a member of satsang. Though satsang may not be as 100% strength of the class, but 80%, that is okay, because we cater the most of the people in the society, so we want to go that way. I think I have covered all the important points. Once again, thanks to Singapore for being with Vishwas Global Team. Vishwas Global Team is getting one of the strongest spiritual organization, NGO, in the world. That is being appreciated by Tirumala Devasthanam, ISKCON, INMIA, and all this mission I have appreciated. And that is because the power of Vishnu Sahasranamam and the entire team, especially in Singapore, the leaders, Mudirani Ambika, and earlier Pati Hema, plus other coordinators. And from India, coordinated by Saranya, we have no issues. In fact, we work like a family only in Singapore. I praise him and Naran. Thank you for this opportunity. Be with us. Let us strengthen this mission further for the growth of Singapore Satsang and for the universal peace. Thanking again to Sriman Narayanan and all of you for the opportunity. Over to Imam, but also Happy New Year 2021. It's another 10 days, 10 days we are going to get New Year. Though we don't celebrate English New Year, but still it's a calendar year. Let us pray Sriman Narayanan for COVID-free 2021, so that in the month of either May or in December 2021, we all meet in India. In a big way in Tirumala, more than 3,000-4,000 people all over the world should meet. Perumal can do it. I think Devasthanam has assured. So we will have to do that. Thank you, Udayarani, for the opportunity. Over to you, Ma. Thank you, sir. Thank you for the kind, lovable words for us and the blessings on this auspicious day. We are so blessed to hear your speech today. And I would now request one of the Singapore volunteer, Ms. Olam Ambika, to share her Vishnu Sahasranama experience with Vishwas Institute to all the students here. Om Namo Narayana. Namaskaram all. I am Ambika from Singapore. Happy to be part of this inauguration meeting. I learned recitation of Sahasranamam from Vishwas Institute in first batch.
In Singapore, first batch was started in June 2020. Earlier, I don't know how to decide the namas. After I joined the Vishwas Institute in June, I learned how to recite Vishnu Sahasranamam perfectly in 18 days course. Our gurus are teaching dedicatedly and patiently to all students. It inspired me to continue as volunteer for new batches since then. And I pranam. Here is my guru, Dr. Shivaramakrishnan sir, also here. Namaskaram, sir. And thank you. Thank you one and all to giving this opportunity. Thanks to Vishwas Institute and our beloved Gurujis for giving me this opportunity. Thank you so much, Ambika. Thanks thank for sharing you. Your experience. Thank you, Udaya. And I would now request one other Singapore voluntary, Ms. Udaya Rani, to share her Vishnu Sahasranama experience with Vishwas Institute. Thank you, Ambika. Thank you for providing such an opportunity to me in this forum here. Om Namo Venkateshaya. My one-time goal was to recite Vishnu Sahasranamam without any glitch. And so I did not get a chance to go to Gurukula to study that. It was always my dream, and I could able to achieve my goal with the help of Vishwas Institute this year, 2020. So I was also part of Ambika Ji's batch. And me and my kid, we both of us joined in June, so several months ago, in Vishwas Institute to study Vishnu Sahasranama chanting. And our Guruji was Mr. Shivaramakrishnan Guruji. Thank you, Guruji. We studied our Guruji is so patient, and he's an expert, and he's the one who taught us everything. And again, I should thank Sridhar sir to give such an opportunity for all the devotees, for all such students like me across the globe. And he is such a wonderful person who brought this opportunity to everyone. So special thanks to Sridharan sir. With this, I also, Narayana has blessed me to volunteer some of my time for some of the Singapore batches for coordination work. So I was so blessed to, get that opportunity. And so I should thank all the faculties, all the Gurujis, and thanks to Vishwas, thanks to everyone. Thanks, Ambika. Over to you. Ambikaji, only once again, you have asked everybody to share the experience. I have not shared my experience, no. So, without your permission, yeah. Please share your experience. Morning, I have forgotten only one statement, ma. The morning, Sharmaji was also telling about power of Vishnu Sahasranamam. There cannot be a better proof than Vishwas today, Vishwas Global Team. Because the last 6 months, a lot of people like you have learned and started satsang and be a leader means that is the power of Vishnu Sahasranam. Because so many satsang is not criteria, so many people like that, so many learning also. But you have learned thoroughly, and not only you are created satsang, but also there are so many faculties. So this entire thing is the power of Vishnu Sahasranam. That is what we are carrying to the society. Because all the six satsang, we had about 80 only in Chennai about 2 years back. Today we are proud to say 250 satsang means 170 satsang. They have learned this Mahamantra in the last 6 months only. So in 6 months' time, they have learned and they are satsang means there cannot be any better things to the society. Thanks once again to Sriman Narayanan and our Vishwas Global Unity. This is the biggest strength. We continue our journey only by praying Sriman Narayanan, by chanting Sahasranamam. Thank you. Over to you, again. Sorry to have interrupted. Bye. Thank you. Thank you, sir. Thank you very much. We are now on the schedule to start our mass chanting by our Singapore satsang, all five groups. So we shall starting with the first satsang group now. Ambika, can you please start?
Yes, Surya, we will start. Om Shuklam Bharadaram Vishnam Shashivarnam Chaturbhujam Prasannavadhanam Dhyayet Sarva Vighnopashantaye Yasad Virada Vakra Dhyav Parishadhyav Parashatam Vighnam Nighanti Shatatam Vishvakshinam Tamashraye Vyatam Vasishta Naptaram Shaktai Pautramakalmasham Parasharatma Jambande Shukatatam Taponidhim व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्म संसार बन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभ विष्णवे ओम नमो विष्णवे प्रभ विष्णवे श्री वैशंपायन उवाच श्रुत्वा धर्मान शेषेन पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत युधिष्ठिरौ उवाच किमेकं दैवतं लोकं किं वाप्येकं परायणं स्तुवन्नं कं कमर्चन्तः प्राप्नुयुत् मानवः शुभम् को धर्म सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसार बन्धनात् भीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन्नमस्जंश्च यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखादिगो भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूताभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरच्चेन्नरः सदा परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्मा परमं यः परायणम् पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो व्ययः पिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोऽनुष्टुप् तथा देवो भगवान् देवकीसुतः अमृतांशुद्भवो बीजं शक्तिर्देवकीनन्दनः त्रिसामाहृदयं तस्य शान्त्यर्थे विनियुज्यते विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् अस्य श्रीविष्णुर्दिव्यसहस्रनामसूत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतांशुद्भवो भानुरिति बीजं देवकीनन्दनसृष्टेति शक्तिः उद्भवः क्षोभनो देव इति परमो मन्त्रः शङ्खबृन्नन्दकीचक्रीति कीलकं शाङ्गदन्व गदाधर इत्यर्धं रथाङ्गपाणिरक्षोभ्य इति नेत्रं त्रिसामः सामगस्सामेति कवचम् आनन्दं परब्रह्मयोतियोनिः ऋतुसुदर्शनकाल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानं श्रीमहाविष्णुप्रीत्यर्धे सहस्रनामजपे विनियोगः ध्यानं
क्षीरोदन्वर् प्रदेशे शुचिमणि विलसत् सैकते मौक्तिकानां माला क्लुप्तासनश्च स्फटिकमणि निभैर्मौक्तिके मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचिते मुक्तपीयूषवर्षैः आनन्दीनः पुण्यादरि शङ्कपाणिर्मुकुन्दः भूपादौ यस्य नाभिर्वियदसुरनिलश्चन्द्र सूर्य उच नेत्रे कर्णावाशा शिरोभ्यो मुखमपि दहनयस्य वास्तेयमग्निः अमृतस्तं यस्य विश्वं सुरनरकोभोगि गन्धर्वदैत्यैः चित्रं रमण प्रियते तं त्रिभुवनवभुजं विष्णुमीशं नमामि ॐ नमो भगवते वासुदेवाय शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं क्षुपाङ्गम् लक्ष्मीकान्तं कमलनयनं योगिकृद्यानकम्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथम् श्यामं कौशेवासिताङ्कं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकाय दाक्षं विष्णुं वन्दे सर्वलोकैकनाथम् नमः समस्त भूतानां आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे ससङ्कचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुवेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं छायायां पारिजातस्य हेमसिंहासनोपरि आसीनाम्बुदस्याममायताक्षमलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणीसत्यभामाभ्यां सहितं कृष्णमाश्रये ॐ विश्वस्मै नमः विश्वं विष्णुर्वशत्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षि क्षेत्रज्ञोऽक्षर एव च योगो योगविदान्नेत प्रधानः पुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः शर्वशिवस्थानुर्भूताधिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयम्भूशम्भुरादित्यः पुष्कराक्षो महास्वनः अनाधिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो मरप्रभुः विश्वकर्मा मनुष्वस्तविष्टस्थविरो ध्रुवः अघ्रायः शाश्वतः कृष्णो लोहिताक्षः प्रदर्दनः प्रभूतस्त्रिककुद्धामा पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्श कृतज्ञकृतिरात्मवान् सुरेशः शरणं शर्मा विश्वरेताः प्रजाभवः अह संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वर सिद्धिः सिद्धिः सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगा विनिसृतः वसुर्वसुमना सत्यः समात्मा सम्मितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयो निःशुचिस्रवः अमृतः शाश्वतस्थानुर्वरारोहो महातपः सर्वगस्सर्वविद्भानुर्विश्वक्तिनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षश्चुरात्यक्षो धर्मात्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्जंश्चतुर्भुजः प्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगतादिजः अनको विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुर्रमोघश्चुचिरुचितः
अदीन्द्रसंग्रह सर्गो धृतात्मा नियमो यमः वेद्यो वैद्य सदा योगी वीरः माधवो मधुः अदीन्द्रियो महामायो महोत्साहो महो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्यवभुश्रीमान् अमेयात्मा महाद्रिदृक् महेश्वासो महीभर्ता श्रीनिवासत्सताङ्गदिः अनिरुद्धस्रुरानन्दो गोविन्दो गोविताम्बदिः मरीचिर्दमनो हंस सुपर्णो भुजगोत्तमः हिरण्यनाभसुतपाः पद्मनाभ प्रजापतिः अमृत्युस्सर्वदृक्सिंहाः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्शनः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषस्रव्ये वाचस्पतिरुदारधीः अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरनः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः अह संवर्तको वह्ने रनिलो धरणे धरः सुप्रसादः प्रसन्नात्मा विश्वधृक् विश्वभुक् विभुः सत्कर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्ट शिष्टकृच्छुचिः सिद्धार्थ सिद्ध संकल्प सिद्धिद सिद्धि साधनः वृषाही वृषभो विष्णुर् वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्त श्रुति श्रुति सागरः सुभजो दुर्धरो वाग्मी महेन्द्रो वसुतो वसुः नैकरूपो बृहद्रूपस्सिपिविष्टप्रकाशनः ओजस्तेजोद्युतिद प्रकाशात्मा प्रतापनः रुद्रस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतांशूद्भवो भानुःशशिबिन्दुःसुरेश्वरः औषजं जगतस्येतस्सत्यधर्मा पराक्रमः भूतभव्यभवन्नाथ पावनो पावनो नलः कामः कामकृत्कान्त कामप्रद कामकामप्रद प्रभुः युगादिकृद्युगावर्तो नैकमायो महासनः अदृश्यो व्यक्तरूपश्च सहस्रजिता इष्टो विशिष्टशिष्टेष्टशिखण्डि नहुषो वृषः क्रोधः क्रोधकृत्कर्त विश्वभानुर्महाद्रः अच्युतप्रत प्राणः प्राणदो वासवार्जुनः वासवानुजः अपनिधि प्रदिष्टाना प्रमर्थप्रतिष्ठनः स्कन्दस्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारशूरशौर्यजनेश्वरः अनुकूलशतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभोरविन्दाक्ष पद्मगर्भशरीरभृत् महर्धिर्वृद्धो वृद्धात्मा महाक्षोगरुडध्वजः अतुलशरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः वृक्षरोहितो मार्गो हेतुर्दामोदरसहः महीधरो महाभागो वेगवानमिताशनः उद्भवः क्षोभणो देवश्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानतो ध्रुवः परद्दिः परमस्पष्टस्तुष्टः पुष्टः सुभेक्षणः
रामो विरामो विरदो मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैहुण्डः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरथोक्षजः ऋतुसुदर्शनः कालः परमेष्टिपरिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोहो महाधनः अनिर्भिन्नस्तविष्ठो भूर्धर्मलोको महामहः नक्षत्रनेमिर्नक्षत्री क्षमः क्षामः समीहनः यज्ञयुज्यो महेज्यश्च कृतुः सत्रं सदाङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रद सुमुग सूक्ष्म सुघोष सुगद सुहृत् मनोहरो जित क्रोधो वीर बाहुर्विदारणः स्वापन स्ववशो व्यापी नैकात्मा नैक कर्म कृत् वत्सरो वत्सलो वत्सी रत्न रत्न गर्भो धनेश्वरः धर्मगुप्धर्म कृत् धर्मी सत सक्षरम अक्षरम् अविज्ञाता सहस्रांशु विधाता कृतलक्षणः गभस्तिनेमि सत्वस्तस्सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवपृत्पुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कभीन्द्रो भूरि दक्षिणः सोमपोमृतपः सोमः पुरुचित्पुरुषोत्तमः विनयो जय सत्यसन्धो दाशार्हः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्धो मितविक्रमः अम्भो निधिरनन्दात्मा महोदधिशयोऽन्तकः अजो महार्ह स्वाभाव्यो जीतमित्रः प्रमोदनः अनन्तो नन्दनो नन्दस्सत्यधर्मा त्रिविक्रमः महर्षिकपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गकृताङ्कृतकृत् महावराहो गोविन्दस्सुषेण कणकागति गुग्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदा स्वाङ्गो अजित् कृष्णो दृढशङ्करश्चिनोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः बहवान् बहः नन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यसहिष्णुर्गतिसत्तमः वाकण्डपरशुर्दारुणो द्रविणप्रदः दिश्वसर्वदृग्यव्यासो वाचस्पतिरयो निजः त्रिसामा सामगः साम निर्वाणं देशजं निशके संन्यासकृच्छमः शान्तो निष्ठा शान्तिः परायणम् शुभाङ्गशान्तिदस्रष्टा कुमुदकुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्ष श्रीवास श्रीपतिश्रीमताम्बरः श्रीदश्रीश श्रीनिवास श्रीनिधिश्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमान् लोकत्रयाश्रयः स्वक्ष्वस्वङ्गस्वता शतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिर्चिन्न संशयः उधीर्नसर्वचक्षुरणीश शाश्वता स्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरतिः प्रद्युम्नो मितविक्रमः कालनेमि निहावीरः शौरिः शूरजनेश्वरः
त्रिलोकात्मा त्रिलोकेश केशव केशिहा हरिः। कामधेव कामपालक कामी कांतकृतागमः अनिर्देशव पुरविष्णुर् वीरो नन्दो धनंजयः ब्रह्मण्यो ब्रह्मविद् ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजः महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः तव्यस्तव प्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वासुदेवो वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गतिः सत्कृतिस्सत्ता सद्भूतिस्सत्परायणः शूरसेनो यदुष्टेष्ठसंनिवासस्तुयामुनः भूतावासो वासुदेवस्सर्वासुनिलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोऽथापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तशतमूर्तिशदाननः एको नैकस्तवः कः किं यत्तपदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गति वीरः विषमशून्यो कृताशीरचलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकतृक् सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजो वृषोद्युतिधरः सर्वयत्र स्फृताम्बरः प्रग्रहो विग्रहो व्यक्रो नैकशृङ्गो कदाग्रजः चतुर्मूर्तिश्चतुर्बाहुः चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश् चतुर्वेदविवेकवात् समावर्तो निवृत्तात्मा दुर्जयो दुरधिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः। शुभाङ्गो लोकसारङ्गसुतं तस्तन्तु वर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दोरस्तुलोचनः अर्को वाजशनशृङ्गी जयन्तस्वि सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महावृद्धो महागतो महाभूतो महाभूतो महानिधिः कुमुद कुन्दर कुन्द पर्जन्य पावनो निलः अमृतांशो अमृद्भव अमृतभवो सर्वज्ञ सर्वतोमुखः सुलभ सूत्र सिद्ध सदृजित् शत्रुदावनः नैक रोदो धूम्रो धूम्रोद्वस्त सारूरांध्र निषूदनः सहस्राचित् सप्तहिव सप्तैघा सप्तवाहनः अमूर्तिरणगो चिन्त्यो भयकृद्भयनाशनः अनुर्बृहत्कृशत्सूलो गुणबृन्दिर्गुणो महान् अद्रुदत्सुस्वस्वाश्वत्राग्भं सोवंशवर्धनः भारभृत्कथितो योगी योगिश्च सर्वकामदः आश्रमश्रवणक्षाम सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः स
सत्सात्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्होर्ह प्रियकृत् प्रीतिवर्धनः विहाय सगतिर्ज्योतिर्सुरुचिर्हुतभुग्विभुः रविविरोचनः सूर्यः सविता रविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकजोग्रजः अनिर्विन्न सदामर्षि लोकाधिष्ठानमद्भुतः सनातनतन्तमः कपिल कपिरव्ययः स्वस्ति दस्वस्ति कृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरौद्रः कुण्डली चक्री विक्रम यूर्जित शासनः शब्दातिगः शब्दसः शिशिरः सर्वरीकरः अक्रूरस्तेशलो दक्षो दक्षिणक्षमिणां वरः विद्वत्तमो वीतभयः पुण्यः श्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापहः चतुरश्यो गभीरात्मा विदिशो व्याधिशो दिशः अनादिर्भूर्भुवो लक्ष्मीश्रुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो दाता पुष्पहाशः प्रजागरः ऊर्ध्वगः सप्तदाचारः प्राणदः प्रणवः पनः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजराधिकः भूर्भुवस्वस्तरुस्थारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञकृद्यज्ञी यज्ञभुग्यज्ञसाधनः यज्ञान्तकृद्यज्ञकूयमन्नमन्नादेव च आत्मयोनिस्वयं जातो वैकानः सामगायनः देवकी नन्दनश्चष्ट क्षितीशः पापनाशनः शङ्खभृन्नन्दकी चक्री शार्ङ्गधन्वा गदाधरः रताङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः श्रीसर्वप्रहरणायुध ॐ नम इति वनमाली गदीशाङ्गी शङ्की चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाली गदीशाङ्गी शङ्की चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाली गदीशाङ्गी शङ्की चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु श्रीवासुदेवोऽभिरक्षतु ॐ नम इति इदीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दीर्घानाम् अशेषेण प्रयुञ्जतः ॐ विश्वस्मै नमः विश्वं विष्णुर्वशत्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः पूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वश्विवस्थानुर्भूताधिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभूशम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः
सत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो मरः प्रभुः विश्वकर्मा मनुस्त्वष्टा स्थविष्ठस्थविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतर्धनः प्रभूतस्त्रिककुद्धाम पवित्रं मङ्गलं परम्। ईशानप्राणदप्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्ष कृतज्ञकृतिरात्मवान् सुरेश शरणं शर्मा विश्वरेताः प्रजाभवः अह संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरसिद्धः सिद्धिः सर्वादिरच्युतः वृषा कपिरमेयात्मा सर्वयोगविनिस्तृतः वसुर्वसुमना सत्य समात्मा सम्मितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वतो विश्वक्षीणो जनाद वेदो वेद विदव्याङ्गो वेदाङ्गो वेद विद्गविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंष्ट्रश्चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघः शुचिरूर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुश्रीमान् अमेयात्मा महात्रिधृक् महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनोहंसः सुवर्णो भुजगोत्तमः हिरण्यनाभसुतपाः पद्मनाभः प्रजापतिः अमृतः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्माश नस्सस्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धामा सत्यः सत्यपराक्रमः निमिषो निमिषश्रग्वी वाचस्पति रुद्रारदिः अग्रनिर्ग्रामनिःश्रीमान् न्यायो नेता समीरनः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपाट् आवर्तनो निवृत्तात्मा संवृत्ता सम्प्रदामर्दनः अह संवर्तको वनी रानी लोधरनीधरः सुप्रसाद प्रसन्नात्मा विश्वधृग्विश्वभुक् विभुः सत्कर्ता सकृत् साधुर्जनुर्नरायणो नरः असंख्येयो प्रमेयात्मा विशिष्ट शिष्टकृच्युचिः सिद्धार्थ सिद्ध संकल्प सिद्धि सिद्धि साधनः वृषाही वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्त श्रुतिसागरः सुभुजो दुर्धरो वाग्मि महेन्द्रो वसुदो वसुः नैकरूपो बृहत्रूपस्विविष्ट प्रकाशनः ओजस्तेजो दुदिदरः प्रकाशात्मा प्रतापनः रुद्धस्पष्टाक्षरमन्त्र सन्त्रांशुर्भास्करत्युदिः अमृतांशुद्भवो भानो शशबिन्दुसुरेश्वरः औषधं जगदस्येदु सत्यधर्मपराक्रमः भूतभव्यः भवन्नादः भवनः भावनो नलः कामः कामकृत्कान्तः कामकामप्रदप्रभुः
युगादिकृत युगावर्तो नैकमायो महासनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्दजित् इष्टो विष्टशिष्टेष्ट शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत् कर्ता विश्वबाहुर्महीधरः अच्युतः प्रतिदः प्राणप्राणदो वासवानुजः अपर्निधिरधिष्ठानमप्रमत्त प्रतिष्ठितः स्कन्दस्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारनस्तारशूरशौरिर्जनेश्वरः अनुकूलः स तावत्तः पद्मी पद्मनिवेक्षणः पद्मनाभो रविन्दाक्ष पद्मगर्भ शरीरभृत् महाद्विवृद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलशरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवांसमितिञ्जयः विक्षरोरोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवानमितासनः उद्भवक्षो वनो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परर्दिः परमस्पष्टस्तुष्टस्पुष्टः सुभेक्षणः रामो विरामो विरतो मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवौ प्रतुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरदो रजक्ष ऋतुः सुदर्शनः कालः परमेष्टि परिग्रहः उग्रः संवक्षरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्तानुः प्रमाणं बीजमव्ययम् अर्धो नर्धो महाकोशो महाभोगो महाधनः अनिर्विन्नस्थविष्ठो भूधर्मयूपो महामकः नक्षत्रनेमिर्नक्षत्री शमः क्षामः समीहनः यज्ञयीज्यो महेजक्षस्कृतुः सत्रं शताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् शूरतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः स्वावसो व्यापी नैकात्मानैककर्मकृत् वत्सरो वत्सलो वस्ति रत्नगर्भो धनेश्वरः धर्मगुर्धर्मकृद्धर्मी सदा सत्क्षरमक्षरम् अविज्ञाता सहस्रां सुर्विधाता कृतलक्षणः गभस्ति नेमिः सत्वस्तः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपितोर्गुप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भुरि दक्षिणः सोमपो मृतपः सोमः पुरुषित्परुषसत्तमः विनयो जयः सत्यसन्धो दशरः सात्वसम्पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्बो निधिरनन्तात्मा महोदधिशयोऽन्तः अजो महर्षि स्वाभाव्यो जितमित्रः प्रमोदनः आनन्दो नन्दनो नन्दस्सच्चधर्म त्रिविक्रमः महर्षि कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदस्साद्यस्य महाशृङ्गः कृतान्तकृत् महावराहो गोविन्दस्सुशेषः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेद्यः स्वाङ्गोजितकृष्णो दृढसङ्कर्षनच्युतः वरणो वारणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णु जगत्
सहिष्णुर्गतिसत्तमः सुधन्वाकण्डपरशुर्धारुणो द्रविणप्रदः दिविस्पृक्सृक्वा वाचस्पतिरयो निजः त्रिसामा सामगस्साम निर्वाणं भेषजं भिषक संन्यासकृच्छमशान्तो निष्ठा शान्तिपरायणं शुभाङ्गशान्तिदस्रष्टा कुमुदः कुवलेशयः गोहितो भूपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवास श्रीपतिश्रीमताम्बरः श्रीदश्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमान् लोकत्रयाश्रयः स्वक्षस्वङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्ति भिन्न संशयः उदीर्णः सर्वतश्चक्षुरनीश शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः शौरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपालः कामी कान्तकृतागमः अनिर्देशवपुर्विष्णुवीरो नन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्म महातेज महोरगः महाक्रतुर्महायज्व महायज्ञो महाहविः स्तव्यस्तवप्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पूर्ण्यकीर्तिरणामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासुः सुयामुनः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो धुर्धरोऽथ पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्ता शतमूर्तिश्शताननः एकोनैकस्तवः किं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमशून्यो घृता श्रीरचलश्चलः अमानीमानदो मान्यो लोकस्वामी त्रिलोदधृक् सुमेधामेधजो धन्यः सत्यमेधाधराधरः तेजो वृषोद्युतिधरः सत्सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहोलोकसारङ्गः सुदन्दुस्तन्दुवर्तनः इन्द्रकर्म महाकर्म कृतकर्म कृताकमः उद्भव सुन्दरसुन्दो रत्ननाभो चुलोचनः अर्गो वाजसनशृङ्गी जयन्दः सर्वविजयी स्वर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः
महाक्रतो महागर्तो महाभूतो महानितिकि कुमुदकुन्दरकुन्दः पर्जन्यः पावनो नीलः अमर्दांसो मृदवपुः सर्वज्ञः सर्वतो मुखः सुलभः सुव्रतस्थितः सदृजित् सदृदाभणः नियक्रातो दुम्बरो स्वतस् सानुरान्धो निषूदनः शतश्राशिस्तब्जिह्वस्तब्दैदास्तब्दवाहनः अमूतीरनघो सिन्ध्यो भयकृद्भयनासनः अनुर्बृहत्कृशस्थूलो गुणबृन्निर्गुणो महान् अधृतस्वधृतस्वास्य प्राग्वंशो वंशवर्धनः भारबृद्खतितो योगी योगीशः सर्वकामदः आश्रमश्रमणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो धण्डो दमयिताधमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्यवान् सात्विकः सत्यः सत्यधर्मापरायणः अभिप्रायः प्रियार्होर्हश् प्रियकृत्प्रीतिवर्धनः विहाय स गतिर्ज्योतिस्सुरुचिर्हृतभुग्विभुः रविर्विलोचनः सूर्यः सवितारविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकजोग्रजः अनिर्विन्नः सदामर्षी लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरव्ययः स्वस्तिदः स्वस्ति कृत्स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरौद्रः कुण्डली चक्री विक्रम युजितशासनः शब्दाधिकः शब्दसः शिशिरः सर्वरीकरः अग्रूरवेषलो दष्टो दक्षिणः समिनाम्बरः विद्वत्तमो वेदभयः पुण्यश्रवणकीर्तनः उद्धारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीररसनच्छन्दो जीवनः पर्यवस्थितः अनन्तरूपो नन्दश्रीजिदमन्युर्भयावहः न च सदृश्रो कबीरात्मा विदिशो व्याधिशो दिशः अनादिपूर्ववो लक्ष्मी शिविरो ऋषिरान्ततः जननो जनजन्मादि देवो भीमपराक्रमः आधारनिलयो दादा पुष्पराज प्रजाकरः ऊर्जपदाचार प्राणद प्रणवपणः प्रमाणं प्राणनिलय प्राणजीवनः तत्त्वं दत्त्वं विधेयात्मा जन्ममित्रुजरादिगः भूर्भुवस्वस्थरुस्थारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृग्यज्ञकृद्यज्ञी यज्ञभृग्यज्ञसाधनः यज्ञान्तकृद्यज्ञगुह्यं मन्नमन्नाद एव च आत्मयोनिस्वयं जातो वैकानस्तामगायनः देवकीनन्दनस्वस्थ क्षितीशः पापनाशनः शङ्खभृन्नन्दकी चक्री शाङ्गधन्वागदाधरः रताङ्गपानिरक्षोभ्यः सर्वप्रहरणायुधः श्रीसर्वप्रहरणायुध ॐ नमः इति वनमाली गदी शाङ्गी शङ्गी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाली गदी श्राङ्गी शङ्की चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाली गदी श्राङ्गी शङ्की चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वासुदेवोऽभिरक्षतु ॐ नमः इति ॐ विश्वस्मै नमः विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञो क्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वशिवस्थाणुर्भूतिहृदिरव्ययः
संभवो भावनो बत्ता प्रभव प्रभुरीश्वरः स्वयंभू शंभुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः विश्वकर्मा मनुस्त्वष्टा स्थविष्टस्थविरो ध्रुवः अग्राह्य शाश्वत कृष्णो लोहिताक्ष प्रतर्दनः प्रभुतस्त्रिककुब्धामा पवित्रं मङ्गलं परम् ईशानौ प्राणदः प्राणौ ज्येष्ठश्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्शा कृतज्ञा कृतिरात्मवान् सुरेशशरणं शर्मा विश्वरेतः प्रजाभवः अह संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषा कपीरमेयात्मा सर्वयोगा विनश्रुतः वसु वसुमना सत्यः समात्मा सम्मितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रो विश्वयोनिः शुचिश्रवा अमृतशाशतस्तानो वरारोहो महातपाः सर्वगः सर्वविद्वान् विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदविक्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृतकृतः चतुरात्मा चतुर्व्यूह चतुर्दंशश्चतुर्भुजः राजिष्णुर्भोजनं भोक्त सहिष्णु जगदादिजः अनगो विजयो जेत विश्वयोनिः पुनर्वशुः उपेन्द्रो वामनः प्रांशुरमोघः शुचिरोजितः अतीन्द्रः संग्रहः सर्गो द्युतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महादितिः अनिर्देशवपुः श्रीमान् अमेयात्मा महादृदृक् महेश्वासो महीभर्ता श्रीनिवासस्तां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिरथमनोहंसः सुवर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृतः सर्वदृक् सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्शनः शान्ता शान्ता विश्रुतात्मा सुरारिः गुरुगुरुतमो धाम सत्य सत्या पराक्रमः निमिषो निमिषः स्वग्विवाचस्पतिरुदारधिः अग्रनिर्ग्रामणि श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्रसाक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृत संप्रवर्धनः अह संवक्त कोवन्हि रनीनो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वधिक् विश्वभुक् विभुको सत्कर्ता सत्कृत साधु जन्मुन्नायनो नरः असंख्येयो प्रमेयात्मा विशिष्ट शिष्टकृत् शुचिः सिद्धार्थ सिद्ध संकल्प सिद्धिदः सिद्धि साधनः वृषा हि वृषभो विष्णुर् विश्वपर्वा विशोधरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः
क्षिपि विष्ट प्रकाशनः ओजस तेजो द्युतिधर प्रकाशात्मा प्रतापनः सिद्ध स्पष्टाक्षरो मंत्र चंद्रांश भास्कर द्युतिः अमृतांशुद्भवो भानस शशबिंदु सुरेश्वरः औषधं जगतस्येतुः सत्य धर्म पराक्रमः भूत भव्य भवन्नातः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृद्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजितनन्तजित् इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रतितः प्राणः प्राणदो वासवानुजः अपां निधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः स्कन्दस्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः शौर्यजनेश्वरः अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्धिर्दृद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विष्करो रोहितो मार्गो हेतुर्धामोदरः सहः महीधरो महाभागो वेगवान् समितः समः सनः उद्भवः क्षोभनो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानस्संस्थानस्थानदो ध्रुवः परार्धिः परम् परमस्पष्टस्तुष्टः पुष्टः सुभेक्षणः रामो विरामो विरतो मार्गो नेयो नयो नयः वीरशक्ति मतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृदुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरदोक्षजः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थानुः प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विन्नस्थविष्ठो भूधर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्री क्षमः क्षामः समीहनः यज्ञयिज्यो महेज्यश्च क्रतुः सत्रं सताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनस्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुद्धर्मकृद्धर्मी सदसत्क्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः
गभस्तिनीमि सत्वस्थ सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवबृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमपो मृतपः सोमः पुरुषित्पुरुषत्तमः विनयो जयः सत्यसन्धो दाशार्वस्सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो अमितविक्रमः अम्भो निधिरनन्तात्मा महोदधिशयो अन्तकः अजो महार्हस्वाभाव्यो जितमित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मत्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदसाध्यक्षो महाशृङ्गकृतान्तकृत् महावराहो गोविन्दस्सुषेण कनकाङ्गदि गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदस्वाङ्गोजितकृष्णो दृढसङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनः भगवान् भगः नन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुदन्वाखण्डपरशुर्दारुणो द्रविणप्रदः दिवस्पृक्सर्वद्रव्यासो वाचस्पतिरयो निजः त्रिसामसामगस्साम निर्वाणाभेषजम्भिषक् सन्न्यासकृच्छम्मशान्तो निष्ठा शान्तिः परायणं शुभाङ्गशान्तिदश स्रष्टा कुमुदः कुवलेशयः गोहितो गोप्तिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्तीनि वृत्तात्मा संक्षेप्ताक्षयमकृच्छिवः श्रीवत्सवक्षा श्रीवासः श्रीपतिश्रीमतांद्वरः श्रीधश्रीश श्रीनिवासः श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमान लोकत्रयाश्रयः स्वक्ष स्वंग सतानंदो नंदी ज्योतिर्घनेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्न संशयः उदीर्ण सर्वतच्चक्षुरनीश शाश्वतस्थिरः भूषयो भूषणो भूति विशोकः शोकनाशनः अनिरुद्धो वीरो नन्दो धनञ्जयः ब्रह्मण्यो ब्रह्मवृद्धम्मा ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्म महातेज महोग्रहः महाक्रातुर्महाव्यज्व महायज्ञो महावपिः स्तव्यस्तव प्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णः पूरयितपुण्यः पुण्यकीर्तिरणं रणामयः मनोजवास् तितकारो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुमनाहविः सद्गतिः सत्कृतः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठ सन्निवासः सुयामुनः भूतवासो वासुदेव सर्वासु निलयो नलः दर्पः दर्पदो दर्तो दुराहरो ता पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरभ्यन्तः
सतमूर्तिस्सनाननः एकोनैकस्सवः कः किम् एतत् पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाम्गदी वीरः विषमशून्यो घृताशीरचलश्चलः अमानीमानदो लोकस्वामी त्रिलोकधृक् सुमेधामेधजो धन्यः सत्यमेधाधराधरः तेजो वृषोद्युतिधरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाधरः चतुर्मूर्तिर्चतुर्व्याहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविवेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः सुभाङ्गो लोकसारङ्गः सुतन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरसुन्दो रत्ननाभः सुलोचनः अर्को वाजसनिशृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाह्रदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो निलः अमृताशो मृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः न्यग्रोदो दुम्बरो श्वद्दश्चाणूरान्ध्रनिषूदनः सहस्रार्चिः सप्तजिह्वः सप्तैधा सप्तवाहनः अमूर्तिरनघोचिन्त्यो भयकृद्भयनाशनः अणुर्बृहत्कृशस्थूलो गुणभृन्निर्गुणो महान् प्राग्वंशो वंशवर्धनः भारभृत्कथितो योगी योगीशः सर्वकामदः आश्रमश्रमणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्हो प्रियकृत् प्रीतिवर्धनः विहस्य गतिर्ज्योतिस्सरुचिर्हुतभुग्विभुः रविर्विलोचनः सूर्यसवितरविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकजो गजः अनिर्विण्णः सदा महर्षिलोकाधिष्ठानमद्भुताः सनातनन्तामः कपिलः कपिरव्ययः स्वस्ति स्वस्ति कृत्स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः आर्द्रा कुण्डली चक्री विक्रम यूर्जितशासनः शब्दगतिः शब्दशीषः सर्वविग्रहः अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणां वरः विद्वत्त्वमुवीत बह्यः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीजितमन्यो भयापः चतुरश्रो गभीरात्मा विदिशो वा व्याधिशो दिशः अनाधिर्भूर्भुवो लक्ष्मी लक्ष्मी सुवीरो रुचिराङ्गदः जननो जन्म जन्माधिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगः सत्यसन्धा सत्पदाचारः प्राणदः प्रणवः प्रणः प्रमाणं प्राणनिलयः प्राणभृत्प्राणजीवनः
तत्त्वं तत्त्वविधेकात्मा जन्म मृत्युजरातिगः भूर्भुवस्वस्तरुस्तारसविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञकृद्यज्ञी यज्ञभुग्यज्ञसाधनः आत्मयोनिस्वयं जातो वैकानस् समगायनः देवकीनन्दनशस्ता क्षितिशपापनाशनः शङ्खबृन्नन्दकीचक्री शार्गदन्वगदाधरः रतङ्गपाणिरक्षोऽभ्यः सर्वप्रहणायुधः श्री सर्वप्रहणायुधः ॐ नमः इति वनमाली गदीशार्गी शङ्की चक्री च नन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवोऽपि रक्षतु वनमाली गदीशार्गी शङ्की चक्री च नन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवोऽपि रक्षतु वनमाली गदीशार्गी शङ्की चक्री च नन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवोऽपि रक्षतु श्रीवासुदेवोऽपि रक्षतु ॐ नमः इति ॐ विश्वस्मै नमः ॐ विश्वं विष्णुर्वशत्सारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभूतभावो भूतात्मा भूतभावनः भूतात्मा फस्ट् पोयि श्री नोडि भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविधाम्नेता प्रधान पुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशर्वशिवस्थानुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभूसंभुरादित्य पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता दादुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभोमरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्तविष्टस्तविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिदक्ष प्रदत्तनः प्रबुदस्थिरगुप्तामः पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठश्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमं क्रमः अनुत्तमो धुराधश्च कृतघ्नकृतिरात्मवान् सुरेशं शरणं शर्मा विश्वरेता प्रजाभवः अह संवत्सरो व्याणं प्रत्ययः सर्वदर्शनः अज सर्वेश्वर सिद्धि सिद्धि सर्वादिरच्युतः रुषा कपीरेये आत्मा सर्वयोग विनुसृतः अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्र विश्वयोनिः शुचिस्रव अमृतस्याश्रितस्थानो वरारो महातपः अह सर्वगः सर्व
सर्वग सर्व विद्वानुर विश्वक्षेनो जनार्दनः वेदो वेद विदव्यंगो वेदांगो वेद विद्कविः लोगात्यक्षक्षुरात्यक्षो धर्मात्यक्षकृताकृतः चतुरात्मा चतुर्व्यूग सदुदंश्रश्चतुर्भुजः प्राजिष्णुर्भोजनं भोक्ता सगिष्णुर्जगदादिजग अनगो विजयो जेता विश्वयोनिर्पुनर्वसुः उबेन्द्रो वामन प्रांशु रमो गशुचिरुचितः अदिन्द्र संक्रग सर्गो त्रिदात्मा नियमो यमः वेद्यो वैद्य सदा योगी वीरगा माधवो मधुः अदिन्द्रियो महामायो महात्सागो मगाबलः। महाबुद्धिर्महावीर्यो महाशक्तिर्महायुधिः अनिर्देश्य बभू श्रीमान् अमेयात्मा महातृद्रत् मगेश्वासो महीभर्ता श्रीनिवास सदाङ्गदिः अनिरुद्ध सुरानन्दो गोविन्दो गोवितांपतिः। मरीचिदमनो हंस सुबर्णो भुजगोतमः हिरण्यनाप सुदाप पद्मनाप प्रजापतिः अमृत्युसर्वदृक्सिंह सन्दाद सन्धिमान् स्थिरः अजो दुर्मशनः शास्ता विश्रुतात्मा सुरारिः। गुरुर्गुरुतमो दाम सत्य सत्य पराक्रमः निमिषो निमिषश्रक्ति वाचस्पती रुतारतिः अक्रनीर्क्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूता विश्वात्मा सहस्राक्षः सहस्रपात् आवर्धनो निवृतात्मा संवृतः प्रमद्दनः अगसंवत्को वह्निरनीलो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वदृक् विश्वभुक् विभुः सत्कर्ता सत्कृत्त साधु जह्नुर्नारायणो नरः असंगेयो प्रमेयात्मा विशिष्ट शिष्टकृच्छुचिः सिद्धाद सिद्ध संकल्प सिद्धिद सिद्धि साधनः। वृषा हि वृषभो विष्णुर्विषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तश्रुतिसागर सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुं नैकरूपो बृहद्रूपो शिपिभिश्च प्रकाशनः ओजस्तेजो द्युतिधरः प्रकाशात्मा प्रतापनः रिद्धस्पक्षशरो मन्त्रश्चन्द्रांशुर्भास्कर द्युतिः अमृतांशुद्भवो बानुशशबिन्दु सुरेश्वरः औषधं जगत्सेतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पावनः पावनो नलः कामः कामकृत्कान्तः कामकामप्रदः प्रभुः युगादि युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्र जिदानन्तजितः इष्टो विष्टश्चिष्टे शिखण्डी महुषो नहुषो वृषुः क्रोधः क्रोधकर्ता विश्वबाहुर्महीधरः अच्युतं प्रतिदं प्रतिदः प्राणः प्राणदो वासुवानुजः अपानिधिर् दिष्टान मम प्रतः प्रतिष्ठतः स्कन्दस्कन्ददरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः। अशोकस्तारनस्तारशूरशौरिजनेश्वरः अनुकूलश्च दावर्त पद्मी पद्मनिवेक्षणः पद्मनाभोरवीन्द्राक्षः पद्मगर्भशरीरभृत् महर्दिरुद्रो वृद्धात्मा महाक्षो गरुडध्वजः अतुलशरवो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरोरोहितो मार्गो हेतुर्दामोदरः स महीधरो महाभागो वेगवान् अमिताशनः उद्भवशोभनदेवः श्रीगर्भः परमेश्वरः
करणं कारणं कर्ता विकर्ता गहनो गुह व्यवसायो व्यवस्थान संस्थान स्थानदो ध्रुवः परर्दिः परमस्पष्ट पुष्ट पुष्ट सुवेक्षणः रामो विरामो विरदो मार्गो नेयो नयो नेयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्म विदुत्तमः वैकुण्ठपुरुष प्राण प्राणद प्रणवपृदुः हिरण्यगर्भ शत्रुघ्नो व्याप्तो वायुरदोक्षज ऋतुसुदर्शन काल परमेष्टी परिग्रह उग्र संवत्सरो दक्षो विश्रामो विश्वदक्षिण विस्तारस्तावरस्तानु प्रमाणं बीजमव्ययम् अद्दो नद्दो महाकोशो महाभोगो महादनः अनिर्विन्नस्तविष्टो भूर्धर्मयूपो महामकः नक्षत्रनीमिर्नक्षत्री क्षमक्षामः समीहनः यज्ञैज्यो महेज्यश्च क्रतुसत्रं सताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतस्सु मुखः सूक्ष्मः सुघोषस्सु कदः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनस्वावशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मकृद्धर्मी सदसत्क्षरमक्षरम् अविज्ञाता सहस्रांशुर्विदाता कृतलक्षणः गमस्तिनेमिस्तत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देववृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतबुद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपोमृतपस्सोमः पुरुषोत्तमः विनयोजयः सत्यसन्धो दाशार्हः सत्त्वदाम्पतिः जीवो विनयता साक्षी मुकुन्दो मितविक्रमः अम्बो नदी प्रणन्तात्मा महोदधिशयोऽन्तकः अजो महाजस्वाभावो जिता मित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गकृतान्तकृत् महावराहो गोविन्दः सुषेण कनकाङ्कति कुह्यो कबीरो गहनो गुप्तश्चक्रकथातरः वेदास्वाङ्गोचितः कृष्णो दृढशङ्कर्षणोचितः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् बगहानन्दी वनमाली अलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्कदिसत्तमः सुदन्वा खण्डपरशुर्दारुणो द्रविणप्रदः दिविस्बुक् सर्वदिग्व्यासो वाचिस्पतिरयो निजः त्रिसामा सामगः सामा निर्वाणं भेषजम्बिष संन्यासकृत् समः शान्तो निष्ठा शान्तिः परायणम् सुपाङ्कः शान्तितः स्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवास श्रीपतिश्रीमताम्बरः श्रीधश्रीशश्रीनिवास श्रीनिधिश्रीविभावन श्रीधर श्रीकर श्रेय श्रीमान् लोकत्रयाश्रय स्वक्षक स्वांग सदानंदो नंदिर्ज्योतिर्गणेश्वरः विदात्मा विदेयात्मा सत्कीर्ति छिन्न संशय उदीर्ण सर्वतच्चक्षुरनीशस्साश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुदात्मा विशोधनः अनिरुद्धो प्रतिरुद्धः प्रद्युम्नो वितविक्रमः कालनेमि व्यहावीरः शौरिः शूरजनेश्वरः
त्रिलोकात्मा त्रिलोकेश केशव केशिहा हरि कामदेव कामपाल कामी कांतकृतागम अनिर्देश्य वपुर्विष्णुर्वीशो वीरो नंदो धनंजय ब्रह्मज्ञो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्म विद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मण प्रिय महाक्रमो महाकर्मा महातेजा महोरगा महाकर्तुर्महायज्ञा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रं स्तुतिस्तोतारण प्रिय पूर्ण पूरयिता पुण्य पुण्य कीर्तिर्नामय मनोजवस्तीतकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमन्नाहविः सद्गतः सत्कृतः सत्ता सद्भूतः सत्परायणः सूरसेनो यतुश्रेष्ठः सन्निवासः सुयामुनः भूतवासो वासुदेवः सर्वासु निलयो नलः दर्भः दर्भदो दृप्तो दुर्धरोता पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तशतमूर्तिस्सतानः एको नैकश्रवकः किं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनादो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वाराङ्गसन्दनाकतिः वीरः विषमः शून्यो कृताशीरसलच्चलः अमानीमानधो मान्यो लोकस्वामी त्रिलोकतृत् सुमेधामेतजो तन्यः सत्यमेतातरातरः तेजो वृषो युतितरः सर्वशस्त्रप्रथाम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो कथाङ्क्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेगवात् समावर्तो निवृत्तात्मा दुर्जयो दुरधिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकशारङ्गसुतन्तुस्तन्दुवर्तनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृदागमः उद्भवः सुन्दरः सुन्दो रत्ननाभसुलोचनः अर्घो वाजजनशृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोप्य सर्ववाहेश्वरेश्वरः महाकृतो महाकर्तो महाबोधो महानिधिः कुमुदकुन्दरः कुन्दपर्जन्यपावनो नलः अमृधांसो मृदवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुहृदः सिद्धः शत्रुजित्शत्रुतापणः न क्रोधो तुम्बरो स्वत्थः शाणूरान्तनिषूदनः सहस्राक्षी सप्त जिह्वा सप्तैता सप्तवाहनः अमूर्तिरणगो चिन्त्यो भयकृत् भयनाशनः अनुबृहत्कृतस्थूलो गुणभृद्निर्गुणो महान् अदृतः स्वदृतः स्वास्य प्राक्वंशो वंशवर्तनः पारभृद्गतितो योगी योगीश सर्वकामदः आश्रमश्रमणक्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायप्रियाहोहर्प्रियाकृत्प्रीतिवर्तनः विहाय स कतिर्ज्योति सुरुचिर्हुदबुक् विभुः रविविरोचनः सूर्य सविता रविलोचनः आनन्दो हुतभोक्ता सुखदो नैकजो ग्रजः अनिर्विष्णः सदा महर्षि लोकदिष्टन मद्भुतः सन्तान सान सनातनातन्तमः कपिलः कपीरव्ययः स्वस्तिधि कृत्स्वस्ति स्वस्तिभृक् स्वस्ति दक्षिणः अरुद्रो कुण्डली चक्री विक्रमुर्जितनाशानः शासनः शब्दति शब्दसः शरीरि सर्वरोकरः अक्रूः पेशलो दक्षो दक्षिणी क्षमी नमवरः विद्वातमो वितवया पुण्यक्षो नः
उत्तारणो दुष्कृतिः पुण्यः पुण्यो दुष्स्वप्ननाशनः वीरः रक्षणः सन्धो जीवनः पर्यवस्थितः अनन्तरूपो नन्दश्चिर्जितमन्युर्भयावहः चतुरश्रो गभीरात्मा विदिशो व्याधिशो दिशः अन्नादिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयोदादा पुष्पहासप्रजाकरः ऊद्वगसत्पदाचारः प्राणदः प्रणवपणः प्रमाणं प्राणनिलयः प्राणपृत्प्राणजीवनः तत्त्वं तत्त्वविवेकात्मा जन्मजन्मऋतुजाग्रदः पूर्ववत्स्वस्थरुस्ताः सविता प्रपदामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत्यज्ञकृत्यज्ञी यज्ञबुद्ध्यज्ञसाधनः यज्ञाङ्गकृत्यज्ञगुह्यमण्णमण्णादरेव च आत्मयोनिः स्वयं जातो वैकाणः सामगायनः देवकीनन्दनश्रेष्ठा क्षितीशः पापनाशनः शङ्खभृन्नन्दकी चक्री शार्ङ्गधन्वा गदाधरः रदाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः श्रीसर्वप्रहरणायुध ॐ नमैति वनमाली गदीशाङ्गी शङ्गी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवो विरक्षतु वनमाली गदीशाङ्गी शङ्गी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवो विरक्षतु वनमाली गदीशाङ्गी शङ्गी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवो विरक्षतु श्रीवासुदेवो विरक्षतु ॐ नमैति ओम विश्वमाये नमः ओम विश्वं विष्णुर्वसत्कारो भूत भव्य भवत् प्रभुः भूतकृत् भूतभृत् भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञो सर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नरसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशर्वशिवस्थानुर्भूतादिर्निधिरव्ययः शम्भवो बावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयम्भो शम्भुरादित्यः पुरुषाक्षरो महत्स्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो हृषीकेशः पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्थविष्टस्थविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रदर्दनः प्रभूदस्त्रिकगुप्ताम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुरादर्शः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेताः प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः वसुर्वसुमनः सत्यः समात्मा सम्मितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिशुचिस्रवाः अमृतशाश्वतस्थानुर्वरारोहो महातपाः सर्वः सर्वविद्वानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकात्यक्षः सुरात्यक्षो धर्मात्यक्षः कृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंष्ट्रश्चतुर्भुजः
प्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनगो विजयो जेता विश्वयो अनघो विजयोजेता विश्वयोनि पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमो भ्रष्टुचिरूर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महानायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिद्येजोऽपुश्रीमानमीयात्मा महाविदृक्त महेश्वासो महीभक्त श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदां पतिः हंस सुपर्णो भुजगोत्तमः हिरण्यनाभस्सुतपः पद्मनाभः प्रजापतिः अमृतिः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्शनः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धामः सत्यः सत्यपराक्रमः निमिषो निमिषस्रग्वी वाचस्पतिरुदारधि अग्रनिर्ग्राह्मणी श्रीमा न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षसहस्रपात् आवर्तनो निवृत्तात्मा सम्प्रमर्धनः अह संवर्तको वह्निरनिलोधरणीधरः सुप्रसादः प्रसन्नात्मा विश्वदृग् विश्वभुग् विभुः सत्कर्ता सकृतः साधुर्जह्नुर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टशिष्टकृच्छुचिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः विषाही वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः ओजस्तेजो द्युतिधरः प्रकाशात्मा प्रतापनः रुद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतांशुद्धवो भानुः शशिबिन्दुः सुरेश्वरः औषधं जगतस्येतु सत्यधर्मा पराक्रमः भूतभव्यभवन्नादः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रदप्रभुः युगादिगृत्यावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजितनन्दजित् इष्टो विशिष्टशिष्टेष्टशिखण्डी नौशो नौशो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतप्रतितप्राणप्राणदो वासवानुजः अपां निधिरधिष्ठानम् अप्रमत्तप्रतिष्ठतः स्कन्दस्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारनस्तारशूरशौर्यजनीश्वरः अनुकूलशतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भशरीरभृत् महर्धिरुद्धो वृत्तात्मा महाक्षोगरुडत्वजः अतुलशरभो भीमसमयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवांसमितिञ्जयः वृक्षरोहितो मार्गो रेतोर्दामोदरः महीधरो महाभागो वेगवानमितासनः उद्भवक्षोभनो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुह व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परतिः परमस्पर्श तुष्टपुष्टसुदेक्षणः रामो विरामो विरतो मार्गो नियो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुः ऋतु सुदर्शन कालः परमेष्ठी परिग्रहः उग्र संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणुः प्रमाणं बीजमव्ययम्
अर्थो नर्थो महाकोशो महाभोगो महाधनः अनिर्विन्नस्थविष्टो भूधर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्रे क्षमक्षामः समीहनः यज्ञ इज्यो महेजश्च क्रतुः सत्रं सताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुवृत सुमुख सूक्ष्म सुघोष सुगत सुकृत मनोहरोचित क्रोधो वीर बाहुर्विदारणः स्वापन स्ववशो व्यापी नैकात्मा नैक कर्म कृत वत्सरो वत्सलो वत्सी रत्न गर्भो धनेश्वरः धर्म गुप धर्म कृत धर्मी सदसक्षरम अक्षरम अभिज्ञाता सहस्रांशुर्विदाता कृतलक्षणः गभस्तिनेमि सत्वस्तसिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देववृत्गुरुः उत्तारणो गोपदीर्गोक्ता ज्ञानगम्यः पुरादनः शरीरभूतभृद्भोक्ता कपीन्द्रो पूरिदक्षिणः सोम प्रोमृतपः सोमः पुरुजत्पुरुषत्तमः विनयो जय सत्यसन्धो दशरथ सत्वदाम्पतिः जीवो विनयिता सक्षी मुकुन्तो मिदविक्रमः अबो निधिरनन्दात्मा महोतादि सयोऽन्तः अजो महः सभाव्यो जिदमित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मतिर्विक्रमः महर्षि कपिलाचार्यो मेदिनीपतिः त्रिपदिस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत् महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदास्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोचितः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वा खण्डपरशुर्दारुणो द्रविणप्रदः दिवस्पृक् सर्वदृग्व्यासो वाचस्पतिरयो निजः श्याम गश्यामा निर्वाणं वेशशं विशक् संन्यासकृत् चाम शान्तो निष्ठा शान्ति परायणं शुभंग शुभांग शान्ति स्रस्ता कुमुदः कुवलशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवत्से निवृतात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्स वक्षा श्रीनिवास श्रीपति श्रीमताम्बरः श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमान् लोकतय त्रयाश्रयः स्वक्ष स्वंग सतानंदो नंदिर्ज्योतिर्गणेश्वरः विजितात्मा विजेयात्मा सत्कीर्तिश्चिन्न संशयः उदीर्ण सर्वतश्चक्षुरनीशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अर्चिष्मा नर्चितः कुम्भो विसुतात्मा विशोदनः अनिरुद्धो प्रतिधरः प्रत्युम्नो मितविक्रमः कालनेमिनिहो वीर सौरज सौरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः हरिः कामदेवः कामपालः कामी कान्तकृतागमः अनिद्वेषपरविष्णोर्वीरो नन्दो धनुञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्म ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजो महारगः महाकृत् महायज्ञ महायज्ञो महाहविः तव प्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णः पूर्य इता पुण्यः पुण्यकीर्ति रणामयः मनोजवस् तीर्थकरो वासुरेता वासुप्रदः वासुप्रदो वा वासुदेवो
वसुमना हविहि सद्गति सत्कृति सत्त सद्भूते सत्परायणः सुरेशनो यदुश्रेष्ठ सन्निवास सुयामुनः भूता वासु वासुदेवस् सर्वासु निलयो नलः दर्पः दर्पः दर्पदो दृप्तो दुर्धरो तपराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तशत्मूर्तिशतानः एको नैकः सवः कः किं यत्तत् पद्मनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरहाविषमशून्यो घृताशीरचलश्चलः अमानिमानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधामेधजो धन्यः सत्यमेधाधराधरः तेजो वृषो द्युतिधरस्सर्वशस्त्रभृतांबरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्वेदविदेकपात् समावर्तो निवृतात्मा दुर्जयो दुरधिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गः सुतन्तु तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भव सुन्दर सुन्दुरत्नलाभ सुलोचनः अर्कोवायसन शौरी जयन्त सर्वविजयी सुवर्णबिन्दुरक्षोभ्य सर्ववागीश्वरेश्वरः महाहदो महागर्तो महाभूतो महानिधिः महाभूतो कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो निलः अमृतांशो मृतवपुः स्वर्वज्ञ सर्वतोमुखः सुलभसुव्रतसिद्धशत्रुजिच्छत्रुतामनः न्यग्रोधो दुम्बरो स्पष्टश्चानुरान्ध्रनिषूदनः सहस्राक्षिः सप्त जिह्वः सप्तैः सप्तवाहनः अमूर्तिरनलोचिन्यो भयकृद्भयनाशनः अनुर्बृहत् कृशस्तूलो गुणभृर्निर्गुणो महान् अधृतस्वधृतस्वास्य प्राग्वंशो वंशवर्धनः भारभुत्कथितो योगी योगीश सर्वथामदः आश्रमश्रवणक्षाम सुवर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजित सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियाहोर्हः प्रियकृत् प्रीतिवर्धनः विहाय स गतिर्ज्योतिस्तुरुचिर्हुद्भुद्भिगुः रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तो हुत भुग्भोक्ता सुखदो नैकजोग्रजः अनिर्विन्नः सदामर्षि लोकधिष्ठानमद्भुतः सनात् सनातनतमः कपिलः कपिरव्ययः स्वस्ति दस्वस्ति कृत्स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः रौद्रः कुण्डली चक्री विक्रमयूर्जितशासनः शब्दातिगः शब्दसः शिशिरः शर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिण क्षमिणाम्बरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्त श्रीर्जितमन्युर्भयापहः चतुर्श्रो गभीरात्मा विदिशो व्याधिशो दिशः अनादिभूपवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जन जन्मादि भीमो भीम पराक्रमः आधार निलयो दाता पुष्पः स प्रजापरः उद्भव
सत्पदाचार प्राणदातनवकन प्रमाणं प्राणनिलयं प्राणजीवन तत्त्वं तत्त्वी देवकात्मा जन्म मृत्यु जरागतिः भूर्भुवस्वस्तु स्थार सविता प्रपिता प्रपितामहः यज्ञो यज्ञपतिरज्ज्वा यज्ञांगो यज्ञवाहनः यज्ञभृद् यज्ञकृद्यज्ञि यज्ञभुक् यज्ञसाधनः यज्ञान्तकृद् यज्ञगुह्य वर्णवर्णाद एव च आत्मयोनिस्वयं ज्ञातो वैखानसामगायनः देवकी नन्दनस्रष्टा क्षितीशपापनासनः शङ्खभृन्नन्दकी चक्री श्राङ्गधन्वागदाधरः रताङ्गपाणिरक्षोभ्य सर्वप्रहरणायुधः श्री सर्वप्रहरणायुध ॐ नम इति वनमाली गदीश्राङ्गी शङ्की चक्री च नन्दकी श्रीमानारायणो विष्णुर्वासुदेवो रक्षतु वनमाली गदीश्राङ्गी शङ्की चक्री च नन्दकी श्रीमानारायणो विष्णुर्वासुदेवो रक्षतु वनमाली गदीश्राङ्गी शङ्की चक्री च नन्दकी श्रीमानारायणो विष्णुर्वासुदेवो रक्षतु श्रीवासुदेवो रक्षतु ॐ नम इति इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानामशेषेण प्रकीर्तितं य इदं शृणुया नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमूत्रय च मानवः वेदान्तगो ब्राह्मणस्यात् क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धस्यात् शूद्र सुखं वाप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी चार्थमाप्नुयात् कामान् वाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजां भक्तिमान् यः सदोत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं ज्ञाति प्रधान्यमेव च अचलं श्रीमप्नोति श्रेयः प्राप्नोति अनुत्तमम् न भयं कवचिदप्नोति वीर्यं तेजस्य विनन्तति भवत्यरोको युधिमन् बलरूपगुणविदः रोगत्तो मुच्यते रोगद्वतो मुच्येद बन्धनात् भयन्मुच्येद भेदस्तु मुच्येद पान आपदः दुर्गण यदि त्रात्याशो पुरुषः पुरुषोत्तमम् सुवन्नाम सहस्रेण नित्यं भक्तिसमान्वितः वासुदेवश्रयो मृत्यो वासुदेवपरायणः सर्वपापविद्युतात्मा यदि ब्रह्मसनादनम् न वासुदेवभक्तानां शुभं विद्युत्क्वचत् जन्ममृत्युजराव्याधिभयं नैपोपायते इमं स्तवमिदीयाना श्रद्धा भक्तिसमन्वितः युज्येतात्मसुखाख्याति श्रीकृतिस्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्यौश्च चन्द्रार्कनक्षत्रं खन्दिशो भूर्सदोधृतिः वासुदेवस्य वीर्येण विद्युतादिमहात्मनः ससुरासुरगन्धर्वं सयक्षोरसराक्षसम् जगत्सते विवर्तेदं कृष्णस्य चराचरम् इन्द्रियाणि मनो बुद्धिस्सत्त्वं तेजो बलं धृतिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानामाचार प्रथमं परिकल्पत कल्पतः आचार प्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवा महाभूतादिदातवः जङ्गमाजङ्गमं चेदं जगन्नारायणोद्भवं योगो ज्ञानं तथा साङ्ख्यं विद्याशिल्पादिकर्म च
वेदा शास्त्राणि विज्ञानं एतत् सर्वं जनातनात् एको विष्णुर्महद्भूतं पृथक् भूतान्यनेक्षशः त्रिलोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुवव्ययः इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितं पठेद्येच्छेत् पुरुषश्रेयः प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभुमव्ययम् भजन्ति ये पुष्कराक्षं नते यान्ति पराभवं नते यान्ति पराभवं ॐ नम इति अर्जुन उवाच पद्मपत्र विशालाक्ष पद्मनाभसुरोत्तम भक्तानामनुरुक्तानां त्राता भव जनार्दन श्रीभगवानुवाच यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन कृत एव न संशयः सुत एव न संशय ॐ नम इति व्यासोवाच वासनाद्वासुदेवस्य वासितं भुवनत्रयं सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते श्रीवासुदेव नमोऽस्तु ॐ नम इति पार्वत्य उवाच केनोपायेन लघुना विष्णोर्नाम सहस्रकम् पठ्यते पंडितैर्नित्यं श्रोतुमिच्छाम्यहं प्रभो ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम नाम वरानन ॐ नमः इति ब्रह्मोवाच नमोस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः श्री सहस्रकोटियुगधारिणे नमः ॐ नमः इति संजय उवाच यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम श्री भगवान उवाच अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृताम् धर्म संस्थापनार्थाय संभवामि युगे युगे आर्ता विषन्ना शिथिलाश्च भीताः घोरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायण शब्दमात्रं विमुक्त दुःखास सुखिनो भवन्तु आर्ता विषन्ना शिथिलाश्च भीताः घोरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायण शब्दमात्रं विमुक्त दुःखास सुखिनो भवन्तु कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृतिस्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायति समर्पयामि यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तुते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यून्यानि चातिरिक्तानि क्षमस्व पुरुषोत्तमः सर्वं कृष्णार्पणमस्तु थैंक्स एवरीवन फॉर द वंडरफुल चैंटिंग वी आर सो ब्लेस्ड टू हियर हिज नेम्स मल्टीपल टाइम्स टुडे Now we will be having the bhajans by Singapore volunteer team. Please, others, please be mute and relax and recite bhajan in mute mode. Om Pahi Pahi Gajanana Pahi Pahi Gajanana पार्वती नंदन गजानना मूषिक वाहन
मूषिकवाहन गजानना मोदकहस्ता गजानना शंभुकुमारा गजानना शंकरी बाला गजानना चामर करना गजानना विलंबित सूत्रा गजानना विघ्न विनायक गजानना पाद नमस्ते गजानना पाद नमस्ते गजानना पाहि गजानना पादलिनंदन गजानना पाहि गजानना पार्वती नंदन गजानना मूषिक वाहन गजानना मोदकहस्ता गजानना मूषिक वाहन गजानना मोदकहस्ता गजानना शंभुकुमारा गजानना शंभुकुमारा गजानना शंकरी बाला गजानना श्यामर कर्णा गजानना विलंबित सूत्रा गजानना श्यामर कर्णा गजानना विलंबित सूत्रा गजानना विघ्न विनायक गजानना पाद नमस्ते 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 गजानना गुरुदेवा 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 गुरुवायुर् पुरहरिदेवा गुरुवायुर् पुरहरिदेवा गुरुवायुर् पुरहरिदेवा गुरुवायुर् पुरहरिदेवा हरिनारायण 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 चरणं हरिदेवा चरणं हरिदेवा गुरुदेवा गुरुवायुर्पुरहरिदेवा हरिनारायण चरणं हरिदेवा ओं चरणं हरिदेवा चरणं हरिदेवा ओं चरणं हरिदेवा
गुरुदेवा गुरुदेवा गुरुवायुर्पुर हरिदेवा गुरुदेवा गुरुदेवा गुरुवायुर्पुर हरिदेवा राधे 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 गोविंदा राधे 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 गोविंदा राधे गोविंदा वृंदावन चंदा राधे गोविंदा वृंदावन चंदा अनाथ नाथ दीना बंधु राधे गोविंदा अनाथ नाथ दीना बंधु राधे गोविंदा अनाथ नाथ दीना बंधो राधे गोविंदा अनाथ नाथ दीना बंधो राधे गोविंदा पुराण पुरुष पुण्य श्लोक राधे गोविंदा पुराण पुरुष पुण्य श्लोक राधे गोविंदा राधे गोविंदा वृंदावन चंदा राधे गोविंदा वृंदावन चंदा अनाथ नाथ दीना बंधु राधे गोविंदा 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 जय जय विठ्ठल जय हरि विठ्ठल राधे गोविंदा जय जय विठ्ठल जय हरि विठ्ठल राधे गोविंदा राधे गोविंदा वृंदावन चंदा राधे गोविंदा वृंदावन चंदा अनाथ नाथ दीना बंधु राधे गोविंदा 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 पंडरीनाथ पांडुरंग राधे गोविंदा पंडरीनाथ पांडुरंग राधे गोविंदा राधे गोविंदा वृंदावन चंदा राधे गोविंदा वृंदावन चंदा अनाथ नाथ दीना बंधु राधे गोविंदा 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 राधे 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 गोविंदा राधे गोविंदा वृंदावन चंदा अनाथ नाथ दीना बंधो राधे गोविंदा पुराण पुरुष पुण्य श्लोक राधे गोविंदा राधे गोविंदा वृंदावन चंदा अनाथ नाथ दीना बंधो राधे गोविंदा जय जय विठ्ठल जय हरि विठ्ठल राधे गोविंदा राधे गोविंदा वृंदावन चंदा अनाथ नाथ दीना बंधु राधे गोविंदा पंडरीनाथ पांडुरंग राधे गोविंदा राधे गोविंदा वृंदावन चंदा अनाथ नाथ दीना बंधु राधे गोविंदा अनाथ नाथ दीना बंधु राधे गोविंदा राधे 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 गोविंदा वृंदावन चंदा अनाथ नाथ दीना बंधु राधे गोविंदा अनाथ नाथ दीना बंधु राधे गोविंदा अयोध्या विहारी श्री राम राम रामा अयोध्या विहारी श्री राम राम रामा द्वारका विहारी श्री कृष्ण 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 द्वारका विहारी कृष्ण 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 सप्तगिरि विहारी गोविंद गोविंद सप्तगिरि विहारी गोविंद गोविंद निज भक्त हृदय विहारी श्री
విష్ణుదేవ దేవా నిజ భక్త హృదయ విహారీ శ్రీ విష్ణుదేవ దేవా అయోధ్యా విహారీ శ్రీ రామ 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 అయోధ్యా విహారీ శ్రీ రామ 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 ద్వారకా విహారీ శ్రీ కృష్ణ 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 ద్వారకా విహారీ శ్రీ కృష్ణ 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 సప్తగిరి విహారీ గోవింద గోవింద సప్తగిరి విహారీ గోవింద గోవింద నిజ భక్త హృదయ విహారీ శ్రీ విష్ణుదేవ దేవా నిజ భక్త హృదయ విహారీ శ్రీ విష్ణుదేవ దేవా అయోధ్యా విహారీ శ్రీ రామ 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 దేవీ లక్ష్మీ మా పాయి देवी लक्ष्मी मा पाहि दीन दया करी मा पाहि दीन दया करी मा पाहि देवी लक्ष्मी मा पाहि देवी लक्ष्मी मा पाहि दीन दया करी मा पाही दीन दया करी मा पाही श्रीराति गणये मा पाही श्रीराति गणये मा पाही सर्व मंगले मा पाहि सर्व मंगले मा पाहि सर्व मंगले मा पाहि सर्व मंगले मा पाहि देवी लक्ष्मी मा पाहि दीन दया करी मा पाहि दीन दया करी मा पाहि श्रीराति गणये मा पाहि क्षीराप्ति दयये मा पाहि सर्व मंगले मा पाहि सर्व मंगले मा पाहि देवी लक्ष्मी मा पाहि देवी लक्ष्मी मा पाहि दीन दया करी मा पाहि दीन दया करी मा पाहि राम नमो जय राम नमो राम नमो जय कृष्ण नमो राम नमो जय राम नमो राम नमो जय कृष्ण नमो दशरथ नंदन राम नमो वसुदेव नंदन कृष्ण नमो
ಸದನಂದನ ರಾಮ ನಮೋ ವಸುದೇವ ನಂದನ ಕೃಷ್ಣ ನಮೋ ಅಯೋಧ್ಯ ವಾಸಿ ರಾಮ ನಮೋ ಗೋಕುಲ ವಾಸಿ ಕೃಷ್ಣ ನಮೋ ಅಯೋಧ್ಯ ವಾಸಿ ರಾಮ ನಮೋ ಗೋಕುಲ ವಾಸಿ ಕೃಷ್ಣ ನಮೋ ಸೀತಾವಲ್ಲಭ ರಾಮ ನಮೋ ರಾಧಾವಲ್ಲಭ ಕೃಷ್ಣ ನಮೋ ಸೀತಾವಲ್ಲಭ ರಾಮ ನಮೋ ರಾಧಾವಲ್ಲಭ ಕೃಷ್ಣ ನಮೋ ರಾವಣ ಮರ್ದನ ರಾಮ ನಮೋ ಕಂಸ ವಿಮರ್ದನ ಕೃಷ್ಣ ನಮೋ ರಾಮ ನಮೋ ಕಂಸ ವಿಮರ್ದನ ಕೃಷ್ಣ ನಮೋ ಹನುಮತ್ ಸೇವಿತ ರಾಮ ನಮೋ ವಿಜಯ ಸೇವಿತ ಕೃಷ್ಣ ನಮೋ ಹನುಮತ್ ಸೇವಿತ ರಾಮ ನಮೋ ವಿಜಯ ಸೇವಿತ ಕೃಷ್ಣ ನಮೋ ರಾಮ ನಮೋ ಜಯ ರಾಮ ನಮೋ ರಾಮ ನಮೋ ಜಯ ಕೃಷ್ಣ ನಮೋ ರಾಮ ನಮೋ ಜಯ ರಾಮ ನಮೋ ರಾಮ ನಮೋ ಜಯ ಕೃಷ್ಣ ನಮೋ ರಾಮ ನಮೋ ಜಯ ರಾಮ ನಮೋ ರಾಮ ನಮೋ ಜಯ ಕೃಷ್ಣ ನಮೋ ರಾಮ ನಮೋ ಜಯ ರಾಮ ನಮೋ ರಾಮ ನಮೋ ಜಯ ಕೃಷ್ಣ ನಮೋ ದಶರಥ ನಂದನ ರಾಮ ನಮೋ ವಸುದೇವ ನಂದನ ಕೃಷ್ಣ ನಮೋ ದಶರಥ ನಂದನ ರಾಮ ನಮೋ ವಸುದೇವ ನಂದನ ಕೃಷ್ಣ ನಮೋ ಅಯೋಧ್ಯ ವಾಸಿ ರಾಮ ನಮೋ ಗೋಕುಲ ವಾಸಿ ಕೃಷ್ಣ ನಮೋ ಅಯೋಧ್ಯ ವಾಸಿ ರಾಮ ನಮೋ ಗೋಕುಲ ವಾಸಿ ಕೃಷ್ಣ ನಮೋ ಸೀತಾವಲ್ಲಭ ರಾಮ ನಮೋ ರಾಧಾವಲ್ಲಭ ಕೃಷ್ಣ ನಮೋ ಸೀತಾವಲ್ಲಭ ರಾಮ ನಮೋ ರಾಧಾವಲ್ಲಭ ಕೃಷ್ಣ ನಮೋ ರಾವಣ ಮರ್ದನ ರಾಮ ನಮೋ ಕಂಸ ವಿಮರ್ದನ ಕೃಷ್ಣ ನಮೋ ರಾವಣ ರಾಮ ನಮೋ ಕಂಸ ವಿಮರ್ದನ ಕೃಷ್ಣ ನಮೋ ಹನುಮತ್ ಸೇವಿತ ರಾಮ ನಮೋ ವಿಜಯ ಸೇವಿತ ಕೃಷ್ಣ ನಮೋ ಹನುಮತ್ ಸೇವಿತ ರಾಮ ನಮೋ ವಿಜಯ ಸೇವಿತ ಕೃಷ್ಣ ನಮೋ ರಾಮ ನಮೋ ಜಯ ರಾಮ ನಮೋ ರಾಮ ನಮೋ ಜಯ ಕೃಷ್ಣ ನಮೋ ರಾಮ ನಮೋ ಜಯ ರಾಮ ನಮೋ ರಾಮ ನಮೋ ಜಯ ಕೃಷ್ಣ ನಮೋ ರಾಮ ನಮೋ ಜಯ ರಾಮ ನಮೋ ರಾಮ ನಮೋ ಜಯ ಕೃಷ್ಣ ನಮೋ ರಾಮ ನಮೋ ಜಯ ರಾಮ ನಮೋ ರಾಮ ನಮೋ ಹರೀಶ್ ವಂದನ ನಮೋ ರಾಮ ನಮೋ ಜಯ ಕೃಷ್ಣ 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 ನಮೋ ರಾಮ ನಮೋ ಜಯ ರಾಮ ನಮೋ ರಾಮ ನಮೋ ಜಯ ಕೃಷ್ಣ ನಮೋ ರಾಮ ನಮೋ ಜಯ ರಾಮ ನಮೋ ರಾಮ ನಮೋ ಜಯ ಕೃಷ್ಣ ನಮೋ ರಾಮ ನಮೋ ಜಯ ಕೃಷ್ಣ ನಮೋ ರಾಮ ನಮೋ ಜಯ ಕೃಷ್ಣ ನಮೋ ಪ್ರಭು ರಾಮ ಚಂದ್ರ ಕೇ ದೂತ ಹನುಮಂತ ಆಂಜನೇಯ ಪ್ರಭು ರಾಮಚಂದ್ರ ಕೇ ದೂತ ಹನುಮಂತ ಆಂಜನೇಯ ಪ್ರಭು ರಾಮಚಂದ್ರ ಕೇ ದೂತ ಹನುಮಂತ ಆಂಜನೇಯ ಪ್ರಭು ರಾಮಚಂದ್ರ ಕೇ ದೂತ ಹನುಮಂತ ಆಂಜನೇಯ ಹೇ ಪವನ ಪುತ್ರ ಹನುಮಂತ ಬಲ
धीमा आंजनेय हे पवन पुत्र हनुमंता बलभीमा आंजनेय हे पवन पुत्र हनुमंता बलभीमा आंजनेय हे पवन पुत्र हनुमंता बलभीमा आंजनेया हनुमंता आंजनेया प्रभु रामचंद्र के दूता हनुमंता आंजनेया प्रभु रामचंद्र के दूता हनुमंता आंजनेया Thank you everyone. Thanks to all the volunteers, Singapore volunteers for the wonderful bhajan. We are now nearing the ending part of our function, Lali Song by our lovable Vishwas Singapore kids. Jyotananda Jyoto Mukunda Jyotananda Jyoto Mukunda Jyotananda Jyoto Mukunda Jyotananda Jyoto Mukunda Rave Paramananda Rama Govinda Jyotananda Jyoto Mukunda Rave Paramananda Rama Govinda Jyotananda Jyoto Mukunda Jyoto Jyotananda Jyoto Mukunda Jyoto Jyoto Nandu nintanu cheri nayamu meeranda Nandu nintanu cheri nayamu meeranda Chandravadanalu neeku seva cheyanga Nandu nintanu cheri నయము మీరంగా చంద్రవదనలు నీకు సేవ చేయంగా అందముగా వారిండ్ల ఆడుచుండంగా అందముగా వారిండ్ల ఆడుచుండంగా మందల్ మందల కుదంగం మాముద్దురంగా మందలకు దొంగ మాముద్దురంగా జో అచ్యుతానంద జో జో
അംഗജുനി കന്നമായന്ന ഇടുരാരാ അംഗജുനി കന്നമായന്ന ഇടുരാരാ ബംഗാരു ഗിന്നലോ പാരു പോരാ അംഗജുനി കന്നമായന്ന ഇടുരാരാ ബംഗാരു ഗിന്നലോ ആലു പോരാ దొంగ నీవని సటుల్ బొండు చున్నారా దొంగ నీవని సటుల్ బొండు చున్నారా ముంగిట నాడర మోహనకార ముంగిట నాడర మోహనకార ముంగిట నాడర మోహనకార జో అచ్యుతానంద జో జో ముకుంద జో జో అచ్యుతానంద జో జో ముకుంద జో అంగు గతాల పన్నయ్య చాల అంగు గతాల పన్నయ్య చాల సింగార రచనగ చెప్పేని జోలా అంగు గతాల పన్నయ్య చాల సింగార రచనగ చెప్పేని జోలా సంగతిక సకల సంపదల నీవేల సంగతిక సకల సంపదల నీవేల మంగళమూర్తి రూపట్ల మదన గోపాల మంగళమూర్తి రూపట్ల మదన గోపాల మంగళమూర్తి రూపట్ల మదన గోపాల జో అచ్యుతానంద జో జో ముకుంద రవే పరమానంద రామ గోవింద జో అచ్యుతానంద జో జో ముకుంద జో Thank you, dear students. Narayana wants to go to sleep mode now after hearing your lovable lolly song. So we will quickly finish our next schedule of our function. Here comes the prize distribution announcement for the Vishwas Singapore competition held on 5th of December. We had total of 34 participants on all three groups. After the preliminary rounds, we had 8 participants in group 1 and 3 participants in group 2 and 10 participants in group 3 for the country-wise competition. After a tough competition, our external judges from Singapore Samskrita Bharati had to select 3 prize winners in each category. Group 1 category, first prize worth of $35 cash voucher is presented to Olam Vipul Kumar from Singapore. Second prize worth of $30 cash voucher is presented to Divija Arun, Singapore. Third prize worth of $20 cash voucher is presented to Samhita Harigopal. Another third prize worth of $20 cash voucher is presented to Olam Advit Kumar. Congratulations for all the group 1 category winners. For group 2 category winners, the first prize worth of $35 cash award is presented to Sushal Putta. The second prize worth of $30 cash award is presented to Satvika Harigopal. And third prize worth of $20 cash award is presented to
Rathartika. Congratulations for the, all the second for the group 2 winners. Group 3 yeah, after the first, winners. I want to come in for a second, ma. After I want to drive this video over. Okay, sir. You have to complete some more. Yes, sir. Third category yes, sir, is for spending, sir. Yeah, you do that. I'm done. Give me a 10-minute time. Thank you. Okay, sir. For group 3 category winners, first prize worth of $35 cash award is presented to Swapna Amanaganti. The second prize worth of $30 cash award is presented to Pavani Chiluveru. The third prize worth of $20 cash award is presented to Rajita Krishnan. Congratulations to all the winners. The first group and second group and the third group winners. The special thanks to our Singapore Cash Prize sponsors, Rachna Mehta, Rachna Gupta, Gayatri Dwarkanath and Uday Rani from Singapore. We are now at the ending of our function. Vote of thanks by Udaya. Thank you, Peter sir. Over to you, sir. Yeah, I just want to take a minute now to thanks for the excellent evening. Very excellent one. In fact, I am proud to say that we are associated with, rather not associated. You are a part of this Vishwas Global team and the prize winners, all congratulations. And all those who participated in the finals, everybody is getting the prize. That will be given on the 25th of this month, on the day final. I think there already you got the result, you know, first 2-3 prize you got it. And all the participants are also given some prizes for that. And we are again proud of all the people. But again, as he requested earlier, the first few prizes in the top above 18 years, they should be definitely Vishwas on the faculty. We have got, an, I think, January 3rd, we have got an orientation program by Dr. Raghunandan Sharmaji and the senior faculty like that. So we want them, those, in addition to that, those who want to get more training on the faculty. Now you are all chanting very nicely. If you are interested, you can take that advice from our Guruji also and the method of teaching everything so that Singapore, like the US, we are having 2 batches every day. We have got about 20 faculties there. So there is no problem. Like that, we can have any number of classes in Singapore, managed by Singapore, of Vishwas Singapore team. That is one thing. Number two, another, we have got 6 more days program. In all this program, also same link, you can join, especially morning 7:30 to 8 o'clock, the Tirupavai with meaning daily. I think today we gave only introduction class, introductions Upanyasam. From tomorrow, another 5 more days, we are covering all the 30 bhasanams of Tirupavai. Meaning and both. So that is one more thing. And on the last day, Power of Witness Asanam conference, everyone should attend in the same link. If only 250 people, otherwise you can watch it also on the YouTube like that. That is one. In all the program also, I would suggest all the Mandali coordinators of Sangh and everyone should definitely be part of all the 6 days. That is why we have closed all the classes. And satsang also those who can manage, otherwise we are not compelling the 6 days because this is one of the major global events for in the era of 2000. Am I right, Swaram is there? So that is why we stress that the event, otherwise also from morning till evening, whenever you get time, you can see the various programs in different countries. Tomorrow morning we have Australia, evening Malaysia, day after tomorrow Canada, like that. Different countries, different culture, different everything. The Vishwas Asanam is trying to combine the whole thing. Okay. Sir, you want to say anything, Swaram, sir, before the close of the prayer? Nothing. Yeah. We can and my last request would be for the next month also, we want to have one batch, maybe 1 or 2, anything. Now there is no shortage of faculty. We can have any number of batches. So let us continue this effort so that this Vishwas, Vishwas Asanam Samsthan is getting more stronger and you are all Vishwas Global Team Singapore area. Okay. Udayarani Ambika and the entire coordinators. I wanted to see all the coordinators, ma. Are there anybody here? Coordinator Satsang. Will they come or you can read the names? Yeah, Charanya. Charanya. Namaskaram, sir. Swati Varagini. Then, Pavani. Namaskaram, sir. Namaskaram. Pavani. Swati. Fine. Namaste, sir. Namaste to all of you. Because
as I've been telling, one is class teacher, class coordinator is a job, they are doing good thing. So the satsang coordinators also, they are doing a very big service in the era of Vishnu Sahasranamam and for the society. I know it is very difficult every week, slow back, and I mean, we have to allow it. And if they put something, they won't come, they will miss it. You have to manage all the things. But for a good cause, I think we have to do it. We take more people like that. Once again, I pray Shiva Narayan to give enough strength for you and be with Vishwas in the long way. Okay. Once again, good wishes and happy new year 2021. And 2021, I'm sure Shiva Narayan will be a COVID-free year. And we all will meet in India, maybe in May, along with children in Tirumala, or in December in Chennai, maybe to Tirumala also. Everything is possible with the power of Vishnu Sahasranamam. So, once again, thanks for the celebration of Vishwas Singapore Day. And please do join in the rest of the days in all the countries so that we take the entire world Vishnu Sahasranamam. Over to you, Ma. Om Namo Venkatesaya. Thank you, Srimad Narayan, for the opportunity. Namaste to all of you. Thank you, Ma. Thank you, sir. Thank you for the wonderful words. And we are also happy to announce that we have two winners from Singapore in the international level competition. From Group 1 category, we have Olam Vipul Kumar. And for the Group 3 category, we have Swapna Amanganti. The winners. Congratulations. Congratulations. Yes, thank you, my sir. My mic is started working now. Thank you, sir. Thank you. Sir, she's Swapna. She's Swapna, sir. She's already on the video. In the idea of Shushal Kukka. Yes, and he is Golam Vipul Kumar. Thank you, Vishwas team, for giving this wonderful opportunity for learning and competition also. So, because of competition, we have to go and learn. We try our best to result without any mistake. Thank you. Thank you very much. Thanks. Thanks to all the Gurudis for teaching me very well. Thank you. No, thank you. Thank you to Gurudis also. Thank you both of you. We are now at the end of our function. So firstly, my thanks to Shriman Narayanan to make this event a grand success. Special thanks to our Gurus, main pillars of Vishwas, Director Guruji, Dr. Raghavendra Sharmaji, Dr. Ramabhadranji, Dr. T.J. Sridhar sir, and Mr. Shivaramakrishnan sir for all their support. Our heartfelt thanks to Radha ma'am, Sudha ma'am, Shregar sir, Kalivani ma'am, Sridhar sir for organizing this mega event and also the competitions. Thanks to all the Vishwas faculties, coordinators, volunteers, and heartfelt thanks to the Vishwas Singapore sponsors for the cash award sponsoring for the winners. Special thanks to the Singapore volunteer group members for the bhajans, and the very, very special thanks to the Vishwas kids for the lovable Lali song. Last but not least, we would like to thank all the devotees from all the five satsang groups for the wonderful chanting this evening. Praying Sriman Narayana, we continue this mission in Vishwas Singapore on the new projects. Om Namo Narayana, we are ending the function with an ending prayer by Olam's family. Once again, thank you very much. Thank you very much for the entire team. Okay. Thank we you, are sir. Proud of you. This was India is proud of the global team, that too Singapore unit. Thank you, ma'am. Thank you very much. Sir. Thank you all. Thank you, praying for the Narayan. Thank you. Sri Rama Rama Rame Ti Rame Rame Manorame Sahasranama Tattvayam Rama Nama Varanane. Sri Rama Rama Rame Ti Rame Rame Manorame Sahasranama Tattulyam Rama Nama Varanane. Sri Rama Rama Varanana Om Namaiti. Hare Rama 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 Hare Hare. Hare Krishna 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 Hare Hare. Hare Rama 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 Hare Hare. Hare Krishna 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 Hare Hare. Hare Rama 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 Hare Hare. Hare Krishna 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 Hare Hare. Sarvam Sri Krishna Arpanamastu. Thank you all. Thank you.
we had a very nice evening and congratulations to all the winners and congratulations to all the participants in competition as well as this evening bhajans and sloka recitation. And as a guru, I am finding lot of improvement in the pronunciation. Totally, it is very, Vishwas Institute is very much fortunate to have you all as student devotees, because we are finding lot of improvement in the pronunciation, perfect pronunciation you are able to bring it. We are very happy, the purpose is served, and we will take the mission together in the years to come. Wishing you all the best. Thank you. Thank you. Thank you. Thank you, thank you everyone. Thank you. Thank you. Thank you, everyone. Thank you, sir. Thank you, everyone. Thank you, everyone. Thank you. Thank you, sir. Thank you, everyone. Thank you. Thank you. Thank you, everyone. Thank you. Thank you. Thank you. Thank you, everyone. Thank you, everyone.